येनाक्षरसमाम्नायमधिगम्य महेश्वरात् तत्संज्ञाकणे प्रोक्तं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीम् एवं नवीनस्थानात् वर्गः उज्जयिनीतः नागपुरस्य स्थाने सद्य उज्जयिनीतः वर्गस्य आरम्भः भवति। उभयमपि कालिदासस्य स्थानम् इति सद्य भवतां सर्वेषां किञ्चित् ज्ञानाय अहं गतशनिवासरे अत्र वैस् चान्सलर् इति कुलपतिरूपेण अहं कार्यभारं स्वीकृतवान्। सद्य अत्र निवासस्थानतः मम प्रथमवर्गः एषः। तर्हि इदानीं वयम् अस्माकं पूर्वतनविषयान् वयम् इदानीं वर्तामहे। इदानीं वयं गतदिवसे किञ्चित् त्वरा आसीत् इति कृत्वा तत्र वयं पूर्णं कर्तुं किञ्चित् असमर्थाः जाताः। तत्र किं सूत्रमासीत्? तुल्यार्थैरतुलोपमाभ्यां तृतीया अन्यतरस्याम् इति सूत्रं वस्तुतः अस्माभिः आरब्धमासीत्। कृत्यानां कर्तरि इति सूत्रं तु अस्माभिः कृतं, स विषयः समाप्तः। तर्हि अत्र कृत्यानां कर्तरि वा इति सूत्रं पूर्णम् अस्माभिः चर्चितं। तुल्यार्थैरतुलोपमाभ्यां तृतीया अन्यतरस्याम् इति सूत्रम् अस्माभिः करणीयमस्ति। इदानीं तत्र एवमस्ति, पदच्छेदं पश्यामः। तुल्यार्थैः अतुलोपमाभ्यां तृतीया अन्यतरस्याम् इति तत्र सूत्रमस्ति। तुल्यार्थैः अतुला उपमाभ्यां तृतीया अन्यतरस्याम् इति तत्र एकक्षणं पश्यतु। तुल्यार्थैः अतुलोपमाभ्यां तृतीया अन्यतरस्याम् इति अस्ति। तत्र एवमस्ति, तुल्यः इति अर्थः येषां ते, तुल्यः इति अर्थः येषां ते इति तुल्यार्थाः। तैः तुल्यार्थैः इति तस्य विग्रहवाक्यं। तत्र पुनः तुल्यार्थैः इति शब्दः तुला च उपमा च तुलोपमे, न तुलोपमे अतुलोपमे, ताभ्याम् अतुलोपमाभ्याम् इति तस्य विग्रहवाक्यम्। इति शब्दद्वयं। तत्र प्रथमः शब्दः तत्र तुल्यार्थैः इति तृतीयान्तम्, अनन्तरम् अतुलोपमाभ्याम् इति तदपि तृतीयान्तं, तृतीयाद्विवचनान्तं भवति। तत्र पुनः किमस्ति? तृतीया इति सूत्रे प्रथमा एकवचनं, तत्र पुनः अन्यतरस्याम् इति तत्र विभक्तिप्रतिरूपकम् अव्ययम् इति अस्ति। एवं तत्र चत्वारः शब्दाः सन्ति एतस्मिन् सूत्रे। तुल्यार्थैः अतुलोपमाभ्यां तृतीया अन्यतरस्याम् इति अत्र एतस्य विवरणमस्ति। तत्र अनुवर्तनमस्ति, षष्ठी इति अनुवर्तते। अत्र अनेन सूत्रेण षष्ठी अपि विधीयते, तृतीया अपि विधीयते। विकल्पविधिः अस्ति। तृतीया विकल्पेन तृतीया विधीयते, षष्ठी च इति भवति। अन्यतरस्याम् इति कथनेन तत्र किं किं भवति? तत्र तुल्यार्थैः शब्दैः योगे तुल्य, तुल्यार्थाः इत्युक्ते के? तुल्यः नाम सदृशः,
समः इत्यादि शब्दाः, एते सर्वे तुल्यार्थाः शब्दाः। तुल्यम् इत्युक्ते तुल्यः इत्युक्ते समः, सदृशः इत्यादि अर्थाः भवन्ति, तदेव तुल्यार्थाः। तुल्ये इति अर्थे वर्तमानानां शब्दानां योगे तत्र किं भवति, एष उपपदविभक्तिः अस्ति। उपपदविभक्तिः अस्ति, उपपदषष्टिः अस्ति। उपपदषष्टिः अत्र विधीयते। तुल्यार्थानां योगे, तुल्यार्थशब्दानां योगे तत्र किं भवति, षष्ठी वा भवति, तृतीया वा भवति इति तत्र तस्य अर्थः भवति। तत्र एवमस्ति, तत्र एकः विशेषनियमः अस्ति, अतुलोपमाभ्याम् इति अस्ति। अतुलोपमाभ्याम् इत्युक्ते तस्य आशयः किम्, एतौ द्वौ शब्दौ, तुला इति शब्दः, उपमा इति शब्दः इति एतौ द्वौ शब्दौ तत्र कस्मिन् अर्थे अस्ति, समार्थे अस्ति, तुल्यार्थे अस्ति। तुला इति शब्दः अनन्तरम् उपमा इति शब्दः अपि समानं तुल्यम् इत्यर्थेव भवति। एतेषाम् एतयोः शब्दानां योगे न भवति, तत् त्यक्त्वा इत्यर्थः, तदेव अतुलोपमाभ्याम् इति। तुला अनन्तरम् उपमा इति शब्दद्वयं वर्जयित्वा तुल्यार्थ इतरैः तुल्यार्थैः योगे तृतीया विकल्पेन भवति। तृतीया अभावपक्षे षष्ठी भवति इति अस्ति। तदेव इदानीं काशिकायां पश्यतु, तुल्यार्थैः शब्दैः योगे तृतीया विभक्तिः भवति अन्यतरस्यां पक्षे षष्ठी च, तुला उपमा शब्दौ वर्जयित्वा इत्यर्थः। तत्र तुल्यार्थैः शब्दैः योगे, तुल्यार्थैः शब्दैः योगे तृतीया विभक्तिः भवति अन्यतरस्यां विकल्पेन पक्षे षष्ठी च, तुला उपमा शब्दौ वर्जयित्वा इति। तत्र शब्दद्वयं वर्जयित्वा, तौ शब्दौ द्वौ अपि उपमार्थ तत्रापि तुल्यार्थता अस्ति, परन्तु तयोः योगे अयं नियमः नास्ति। तान् विहाय तयोः शब्दयोः योगे तु न भवति। तत्र तस्य उदाहरणानि अपि सन्ति, तत्र तद्वयं पश्यामः। तत्र पश्यतु, अत्र मम हस्ते तस्मिन् विषये किञ्चित् एकं स्लैड् अस्ति, तद् दर्शयामि अहं, तदनन्तरं वयम् अग्रे गच्छामः। तर्हि सूत्रार्थः स्पष्टः। तत्र पश्यतु, तुल्यार्थैः तत्र शब्दैः योगे तृतीया विभक्तिः भवति अन्यतरस्यामिति, पक्षे षष्ठी च, तुला उपमा शब्दो वर्जयित्वा इति उक्तं। तत्र शेषे विषये तृतीया विधानात् तया मुक्ते षष्ठी एव भवति इति, तत्र षष्ठी विभक्तिः तु अस्ति एव। तुल्यार्थैः योगे तृतीया वा स्यात् इति अस्ति, तत्र पक्षे षष्ठी इति तदपि जातम्। एतावदेव तत्र विवरणमस्ति। इदानीम् अत्र वयं पश्यामः, अत्र पश्यतु, अत्र एकम् उदाहरणमस्ति, तदनन्तरं वयं तत्र गच्छामः। अस्माकं पुस्तके यद् उदाहरणमस्ति तद् वयं पश्यामः एव। प्रथमम् एतत् पश्यामः। अत्र पश्यतु, चन्द्रेण सदृशं मुखम् इति एकम् उदाहरणं। चन्द्रस्य अथवा चन्द्रेण सदृशं मुखं, सदृशम् इति पश्यतु, सदृशम् इति शब्दः तुल्यार्थः। बलरामस्य अथवा बलरामेण तुल्यः सदृशः भीमः इति अस्ति। अत्र सः शब्दः अस्ति, तत्र तुल्यः इति शब्दः अस्ति। तुल्यः इति तत्र तुल्यः इति सदृशः इति अर्थे तत्र किं भवति, तुल्यार्थशब्दः। तत्र पश्यतु, तुल्यार्थैः अतुलोपमाभ्यां तृतीया अन्यतरस्यां, तुल्यार्थैः योगे तृतीया वा स्यात्, अनन्तरं पक्षे तत्र किं भवति, वा स्यात् पक्षे षष्ठी इति उक्तम्। अत्र पश्यतु, षष्ठीपक्षे एवं रूपं भवति, चन्द्रस्य सदृशं मुखम् इति षष्ठीपक्षे भवति। तृतीयापक्षे षष्ठ्यभावे तृतीया भवति, चन्द्रेण सदृशं मुखम् इति भवति। एवं तत्र द्विधा तत्र प्रयोगः भवति, चन्द्रेण सदृशं मुखम् इत्यपि सम्यक्, अनन्तरं चन्द्रस्य सदृशं मुखम् इत्यपि सम्यक् अस्ति। तत्र एतद् उदाहरणद्वयं तत्र अस्ति, तत्र तावदेव तत्र वक्तव्यमस्ति एतस्मिन् विषये। अनन्तरम् अस्माकं पुस्तके तद् वयं पश्यामः, तत्र किमस्ति इति पश्यामः। यदा सिद्धान्तकौमुद्यां
सिद्धान्तकौमुद्यां किम् उदाहरणं दत्तमस्ति इति पश्यतु। तत्र तुल्यः सदृशः समो वा कृष्णस्य कृष्णेन इति तत्र अस्ति उदाहरणं। तुल्यः कृष्णस्य तुल्यः, कृष्णेन तुल्यः, अथवा द्वितीयम् उदाहरणं कृष्णस्य सदृशः, कृष्णेन सदृशः। एवमस्ति। बालमनोरमायाम् अस्ति तस्मिन् विषये। तत्र किमस्ति, तत्र तुल्यार्थैः शेषषष्ट्यां नित्यं प्राप्नुत्या, शेषषष्ठी तु नित्यं भवति, प्राप्तायां तृतीया विकल्पोऽयं। तुल्यैः इति बहुवचनादेव पर्यायग्रहणे सिद्धे अर्थग्रहणं पदान्तरनिरपेक्ष अस्तु त्यजतु। तत्र अतुलोपमाभ्याम् इति पर्युदासात् अनव्यययोग इति एवेदमित्यन्ते इति। तत्र एतावदेव। तत्र बहु विस्तरेण अस्माभिः करणीयं किमपि तथा नास्ति। तत्र एतावत् पर्याप्तम्। अत्र तुल्यार्थैः अतुलोपमाभ्यां तत्र तृतीयान्यतरस्यां कृष्णेन सदृशः इति अस्ति। कृष्णेन सदृशः प्रद्युम्नः वदतु, कृष्णेन सदृशः अन्यस्य कस्यापि भवतु, कृष्णेन सदृशः इति तत्र अतुलोपमाभ्याम् इति अत्र अस्ति। तत्र पदप्रयोजनं पदकृत्यं दर्शयति। तत्र तत्र एवमस्ति पदकृत्यं तत्र एवमस्ति। तत्र तुला इति शब्दः अनन्तरम् उपमा इति शब्दयोः प्रयोगे तृतीया न भवति। तद् दर्शयितुमेव तत्र सूत्रे तत्र तुला उपमा इति शब्दद्वयं तत्र दत्तमस्ति। अतुलोपमाभ्याम् इति। तत्र तुला उपमा वा कृष्णस्य नास्ति इत्यर्थः। तुला उपमा वा कृष्णस्य नास्ति इति तत्र अस्ति। तर्हि तुला इति शब्दः अपि तुल्यार्थः, अनन्तरं उपमा इति शब्दः अपि तुल्यार्थः। परन्तु एतयोः प्रयोगे, एतयोः द्वयोः प्रयोगे तत्र किं न भवति, तत्र तृतीया विभक्ति न भवति। तत्र केवलं षष्ठी विभक्तिः एव भवति। तदेव अतुलोपमाभ्याम् इति तत्र प्रयोग तत्र पदकृत्यम् एवमस्ति एतस्य। तस्मादेव अत्र पश्यतु, कृष्णस्य तुला नास्ति, कृष्णस्य उपमा नास्ति इति अस्ति। तत्र कृष्णेन उपमा इति प्रयोगः न भवति, कृष्णेन तुला इति प्रयोगः न भवति। एतौ द्वौ शब्दौ विहाय अन्येषां शब्दानां, तुल्यार्थानां शब्दानां योगे तत्र तृतीया भवति अथवा षष्ठी विभक्ति भवति इति तस्य कथनस्य आशयः। एवं तत्र तस्य विवरणमस्ति इति। एतावत् तस्य सूत्रस्य विवरणमस्ति। तदा वयम् अग्रिमसूत्रं प्रति इदानीं गच्छामः। चतुर्थी च, तत्र किञ्चित् मुद्रणदोषः अस्ति। चतुर्थी च आशिष्यायुष्य मद्र भद्र कुशल सुखहिता सुखार्थहितैः इति अग्रिमं सूत्रम्। एतस्मिन् प्रकरणे अन्तिमं सूत्रं। चतुर्थी च आशिषि आयुषि इति। तत्र आशिष्यायुष्य मद्र भद्र किं भवति, कुशल सुखार्थहितैः इति। आयुष्यं च मद्रं च भद्रं च कुशलं च सुखं च अर्थं च हितं च तेषाम् इतरेतरयोगद्वन्द्वः आयुष्य मद्र भद्र कुशल सुखार्थहितानि। तैः आयुष्य मद्र भद्र कुशल सुखार्थहितैः इति तत्र तस्य शब्दस्य परिचयः। अत्रापि पश्यामः सूत्रम्। तत्र एवमस्ति। पश्यतु, अत्र कति शब्दाः सन्ति। चतुर्थी इति एकः शब्दः, च इति अव्ययम्, आशिषि इति सप्तमी एकवचनम्, एतदेकसमस्तशब्दः आयुष्यमद्रभद्रकुशलसुखार्थहितैः इति। तस्य विग्रहवाक्यम् अहम् उक्तवान्। तत्र किमस्ति, पुनरपि एकवारं वदामि। आयुष्यं च मद्रं च भद्रं च कुशलं च सुखं च अर्थं च हितं च तेषाम् इतरेतरयोगद्वन्द्वः आयुष्यमद्रभद्र कुशल सुखार्थहितानि इति भवति। तैः आयुष्यमद्रभद्र कुशल सुखार्थहितैः इति तत्र प्रयोगः। तदनन्तरं चतुर्थी इति प्रथमान्तः शब्दः, च इति अव्ययम्, आशिषि इति सप्तम्यन्तशब्दः। आशिषि तत्र षष्ठी इति तत्र अनुवर्तते।
षष्टिविधायकं सूत्रं तत्र उपपदविभक्तिरेव अस्ति अत्रापि आशीर्वादार्थे गम्यमाने इति आशिषि इत्युक्ते आशिषि गम्यमानायाम् आयुष्य मद्र भद्र कुशल सुख अर्थ हित इत्येतैः योगे चतुर्थी विभक्ति भवति इत्यर्थः। चकारः विकल्पानुकर्षणार्थः चकारः अत्र चकारग्रहणेन षष्ठी च इति अस्माभिः तत्र ज्ञातव्यमस्ति। तत्र षष्ठी विभक्तिरपि भवति इत्यर्थः। चतुर्थी च इति चकारग्रहणं तस्मात् तत्र पूर्वसूत्रात् षष्ठीशेषे इति सूत्रात् तत्र षष्ठी इत्यपि तत्र अनुवर्तेत। तर्हि अत्र विकल्पविधिः चतुर्थी च विधीयते अनन्तरं षष्ठी च विधीयते। कस्मिन् अर्थे? आशिष्यर्थे गम्यमाने आशीर्वादार्थे गम्यमाने आयुष्य मद्र भद्र कुशल सुख अर्थ हित एतेषां शब्दानां योगे अथवा एतेषां अर्थानां शब्दानां तेषां शब्दार्थानां पर्याय शब्दानां च योगे शेषत्वविवक्षायां विकल्पेन चतुर्थी भवति पक्षे षष्ठी च भवति इति सूत्रार्थः। एतदर्थैः योगे अर्थ स्वीकारः करणीयः तत्र अर्थमर्यादा स्वीकरणीया शब्दमर्यादा नास्ति। अत्र एतदर्थैः योगे कैः अर्थैः? आयुष्य मद्र भद्र कुशल सुख हित अर्थ हितैः इति तत्र स्वीकरणीयमस्ति। एतदर्थैः योगे चतुर्थी वा स्यात् पक्षे षष्ठी इति तत्र एवं भवति। तत्र पश्यतु तत्र एवमस्ति उदाहरणं पश्यतु आयुष्यं चिरञ्जीवितं कृष्णाय कृष्णस्य वा भूयात् इति एकं वाक्यं। तत्र पश्यतु आयुष्यम् आयुष्यं नाम चिरञ्जीवितं चिरञ्जीवित्वम् इत्यर्थः। आयुष्यं सम्यक् आयु भवतु इति चिरञ्जीवी भव इत्यादिकं वदामः वयम्। आयुष्यं भूयात् कस्मै? कृष्णाय आयुष्यं भूयादिति। तत्र किमस्ति? तत्र आशीर्वादार्थः कृष्णस्य आयुष्यं भूयात् इति आशीर्वादार्थः। तत्र आशीर्वादार्थः भवति इति कृत्वा तत्र कृष्णस्य इत्यपि प्रयोगः भवति कृष्णाय इत्यपि प्रयोगः भवति। आयुष्यम् अद्र भद्र कुशल हर्त सुतर्थैः इत्यर्थः। तत्र चकारेण तत्समुच्चय आगमादिति अवगमादिति भावः। आयुष्य पर्याय चिरञ्जीवितमिति तत्र आयुष्य शब्दस्य पर्यायः चिरञ्जीवितमिति अस्ति। तस्मादेव अत्र शब्दद्वयं दत्तं। पश्यतु किं कृष्णस्य आयुष्यं कृष्णस्य भूयात् आयुष्यं कृष्णाय भूयात् इति एकम् आशीर्वादार्थे अस्ति। आयुष्यार्थे आयुष्यस्य अर्थे अस्ति अपरः शब्दः चिरञ्जीवितं। चिरञ्जीवितम् इत्यपि आयुष्यमेव। तर्हि चिरञ्जीवितं कृष्णाय भूयात् चिरञ्जीवितं कृष्णस्य भूयात् इति चतुर्थी अपि भवति तत्र षष्ठी अपि भवति। उभयतापि प्रयोगः भवति इति तस्य आशयः। द्वयमपि द्विधापि अत्र वस्तुतः किं भवति? चत्वारि वाक्यानि अत्र सन्ति। आयुष्यं कृष्णाय भूयात् आयुष्यं कृष्णस्य भूयात् इति वाक्यद्वयम्। तदनन्तरम् अत्र उभयत्रापि कृष्णाय अथवा कृष्णस्य इति अनेन सूत्रेण तत्र षष्ठी विभक्ति अथवा चतुर्थी विभक्ति। चिरञ्जीवितं तत्र चतुर्थी विभक्तौ चिरञ्जीवितं कृष्णाय भूयात् इति तृतीयं वाक्यं। तत्र षष्ठी विभक्तौ चिरञ्जीवितं कृष्णस्य भूयात् इति। एवम् आहत्य चत्वारि वाक्यानि अत्र सन्ति। चत्वारि वाक्यानि अत्र सन्ति। एवं तत्र एवं तत्र प्रयोगः भवति। किं किमस्ति? आयुष्यं कृष्णाय भूयात् आयुष्यं कृष्णस्य भूयात् चिरञ्जीवितं कृष्णाय भूयात् चिरञ्जीवितं कृष्णस्य भूयात् इति तत्र एवं प्रयोगः भवति। एवं मद्रं भद्रं कुशलं निरामयं सुखं शम् अर्थः प्रयोजनं हितं पथ्यं वा भूयात्। एवं एतत् सर्वाणि वाक्यानि वयं कर्तुं शक्नुमः। अत्र किं कथं वाक्यानां रचना भवति? तत्र
एवं मद्रं कृष्णस्य भूयात्, मद्रं कृष्णाय भूयात्, भद्रं कृष्णस्य भूयात्, भद्रं कृष्णाय भूयात्, कुशलं कृष्णस्य भूयात्, कुशलं कृष्णाय भूयात्। कुशलम् इत्यस्य पर्यायशब्दः निरामयं, निरामयं कृष्णस्य भूयात्, निरामयं कृष्णाय भूयात्। सुगं देवदत्तस्य भूयात्, सुगं देवदत्ताय भूयात्। शम् अर्थः प्रयोजनम् एतत् सर्वं तत्र भवति। एतत् सर्वं तत्र एवम् एतेन सह वाक्यानि कर्तुं वयं शक्नुमः। पथ्यं हितम् इत्यस्य पर्यायः अस्ति पथ्यम्। हितम् इत्यस्य पर्यायः पथ्यम्। कृष्णस्य पथ्यं भूयात्, देवदत्तस्य पथ्याय भूयात्, देवदत्ताय पथ्यं भूयात् इति प्रयोजनम् अर्थः प्रयोजनम् अर्थः इत्यस्यैव अपरशब्दः पर्यायशब्दः प्रयोजनम्। एवं सर्वे शब्दाः तत्र एव अस्ति। तत्र आशीर्वादार्थे भवति एतत्, अन्यथा न भवति। आशीर्वार्थे एतद् भवति। यदा सामान्य स्टेटमेंट भवति, यदा सामान्य प्रयोगः भवति, सामान्यतया वदति कोऽपि कस्यापि विषये, तत्र तु एवं नास्ति। तत्र तु देवदत्तस्य इति षष्ठी विभक्तिरेव भवति। तर्हि तत्र किम् आशिषि किम् इति पदकृत्यं तत्र दर्शयति। तस्य उत्तरमेवमस्ति। प्रत्युदाहरणं देवदत्तस्य आयुष्यमस्ति, देवदत्तस्य आयुष्यमस्ति इति उक्तम्। देवदत्तस्य आयुष्यमस्ति इत्यत्र किमस्ति? तत्र केवलम् एक स्टेट्मेंट अस्ति, तत्र आशीर्वादार्थः नास्ति। तस्य आयुष्यमस्ति इति एक सिम्पल् स्टेट्मेंट अस्ति। तस्मात् तत्र किं भवति? तत्र एवमस्ति, केवल केवलं यदा तत्र आयुष्य अर्थः तत्र न, आशीरर्थः तत्र नास्ति। देवदत्तस्य आयुष्यमस्ति इति एक सिम्पल् स्टेट्मेंट्। भूयादिति वदति, तत्र तु आशीर्लिङ्ग् अस्ति, तत्र आशीर्वादार्थः भवति। तस्मादेव अत्र अत्र अस्ति इति केवलं प्रयोगः, आयुष्यमस्ति, तस्मात् आशिषि अर्थे अत्र प्रयोगः नास्ति। तस्मात् अत्र किं भवति? तदर्थमेव तद् दर्शयितुमेव सूत्रे आयुषि इति शब्दः प्रयुक्तः। व्याख्यानात् सर्वत्र अर्थग्रहणम् इति अस्ति। व्याख्यानात्, व्याख्यानात् इत्यत्र यथा आचार्याणां व्याख्यानतो विशेषप्रतिपत्ति परिभाषा, व्याख्यानतो विशेषप्रतिपत्ति इति अस्ति। विशेष व्याख्यानात् आचार्याणां व्याख्यानात् किं सर्वत्र अर्थग्रहणं करणीयम् इत्युक्ते आयुष्यम् इत्यस्यापि तत्र पर्यायार्थाः स्वीकरणीयाः, मद्रभद्रादीनां करणीयाः, कुशलस्य करणीयं, तत्र सर्वं तत्र करणीयम् इत्यर्थः। अत्र एकः लघुविषयः चर्चितः अस्ति। अत्र सूत्रे मद्रशब्दस्यापि प्रयोगः अस्ति, भद्रशब्दस्यापि प्रयोगः अस्ति। तर्हि तत्र पश्यतु, मद्रशब्दस्य पर्यायः अस्ति भद्रशब्दः। सूत्रे तु अर्थग्रहणं करणीयम् इति उक्तं। तर्हि पुनः एकेन शब्देनैव कार्यं सिद्ध्यति खलु, तत्र पर्यायार्थस्यापि ग्रहणं भवति खलु। यदा इदानीं सूत्रे किम् उक्तम्? अत्र शब्दमर्यादा नास्ति, अर्थमर्यादा अस्ति। अर्थात् केवलं शब्दानां ग्रहणं न करणीयं, शब्दार्थानां ग्रहणं करणीयम् इत्युक्ते तत् पर्यायाणां ग्रहणं भवति इत्यर्थः। तर्हि प्रश्नः एषः, भद्रशब्दस्य पर्यायः अस्ति भद्रशब्दः, भद्रशब्दस्य पर्यायः अस्ति मद्रशब्दः, तर्हि द्वयोः ग्रहणं किमर्थम् इति प्रश्नः। एकस्य प्रयोगेण कार्यं भवति खलु, पर्यायार्थः अस्ति उभयोरपि इति प्रश्ने सति तस्य उत्तरम् उक्तं, मद्रभद्रयोः विषये पर्यायत्वात् अन्यतरो न पठनीयः इति। तत्र किमस्ति? एतयोः द्वयोः पर्यायत्वमस्ति, तस्मात् किं न स्वीकरणीयम् इति अस्ति? पृथक्, तत्र ननु भद्रमद्रयोः पृथक् ग्रहणात् एतदर्थैः इति व्याख्यानम् अयुक्तम्। तत्र मद्रभद्रशब्दानाम् अर्थग्रहणं न करणीयम्। तत्र तस्मिन् अर्थे वर्तमानानां सर्वेषां शब्दानां प्रयोगे अयं नियमः न भवति। केवलं मद्रशब्दस्य अनन्तरं केवलं भद्रशब्दस्य प्रयोगे एव अयं नियमः भवति। तदर्थक अन्येषां शब्दानां प्रयोगे अयं नियमः न भवति। तत्र केवलं षष्ठी एव भवति। अन्यस्य शब्दस्य ग्रहणे तत्र तथा न भवति इति दर्शयितुं तत्र सूत्रे किमुक्तं? मद्रभद्रयोः इति ग्रहणं, द्वयोरपि शब्दयोः ग्रहणम्। अन्यथा
मद्रशब्दस्य ग्रहणेन भद्रशब्दस्यापि ग्रहणं भवति स्म, अथवा भद्रशब्दस्य ग्रहणेन मद्रशब्दस्यापि ग्रहणं भवति स्म। कारणं समानार्थौ अत्र अर्थग्रहणमस्ति, परन्तु अत्र आचार्यः प्रतिपादयति मद्रशब्दस्य समानार्थकभद्रशब्दस्यापि प्रयोगेण अस्माभिः एतत् ज्ञातव्यम्, अनयोः शब्दयोः विषये अर्थग्रहणं नास्ति, तत्र केवलं शब्दग्रहणमेव तत्र करणीयम् इति तत्र व्याख्यानं तत्र दत्तमस्ति। एतेन सह अस्माकं षष्ठी विभक्ति प्रकरणम् अत्र इदानीं समाप्तं भवति। चतुर्थी च आशिष्यायुष्य मद्रभद्र कुशल सुखार्थ हितैः इति तत्र इदानीं सः विषयः अत्र समाप्तः। एतेन सह षष्ठी प्रकरणं समाप्तम्। इदानीं वयम् अग्रे गच्छामः। अग्रिमा विभक्तिः अस्ति सप्तमी विभक्ति अस्ति। सप्तमी विभक्ति इति अग्रिमं सूत्रम्। तत्र प्रथमं सूत्रमस्ति आधारो अधिकरणम् इति। अधिकरणकारकम् विधीयते। अधिकरणकारकविधायकं सूत्रमस्ति आधारो अधिकरणम् इति सूत्रम्। आधारः अधिकरणम् इति तत्र द्विपदं सूत्रम्। आधारः अधिकरणम् इति द्विपदं सूत्रमस्ति। तत्र आधारः इति प्रथमान्तः शब्दः, अधिकरणम् इत्यपि प्रथमान्तः शब्दः, द्विपदमिदं सूत्रम्। द्विपदमिदं सूत्रं भवति। तत्र वयं पश्यामः किञ्चित् इतः। पश्यतु, तत्र विवरणमस्ति, किञ्चित् विस्तृतं विवरणम् अत्र पश्यामः। तत्र क्रियायाः आधारः, आधारः अधिकरणम् इति उक्तं। कस्य इति तत्र विषयः अस्ति, कस्य आधारः अधिकरणं भवति इति प्रश्नः। कारके इति अधिकारः अस्ति, अधिकरणसंज्ञा विधीयते, संज्ञी तु आधारः, आधारः अधिकरणम् इति उक्तम्। परन्तु आधारः नाम कस्यापि आधारः भवति खलु, एवं विना किमपि नास्ति परन्तु तस्य आधारः इति कथं भवति? तर्हि किसका आधारः, कस्य आधारः इति एकः विषयः अस्ति। तर्हि तत्र तस्य आकाङ्क्षा भवति, कस्य आधारः इति विषयः। तर्हि तस्य उत्तरमस्ति क्रियायाः आधारः। क्रियायाः आधारः कारकम् अधिकरणसंज्ञं स्यात्। तर्हि क्रियायाः आधारः इत्युक्ते तत्र क्रियायाः क्रिया इति साक्षात् कस्यापि आधारः न भवति। क्रिया इति कथम् आधारः भवति? क्रिया इति साक्षात् कथम् आधारः भवति? तर्हि तत्तु न भवति। क्रिया तु केवलं कदाचित् कर्तरिप्रयोगे तु कर्ता भवति, अन्यथा कर्मणः अपि आधारः भवति कदाचित्। तर्हि तत्र एवमस्ति, क्रिया इति तस्य साक्षात् क्रिया कस्यापि आधारः नास्ति साक्षात्। तु यदि आधारत्वं भवति क्रियायाः, तत्तु केन भवति? एकं तु कर्तृनिष्ठक्रियायाः आधारं भवितुमर्हति, कर्तृद्वारा भवितुमर्हति, अन्यथा कर्मद्वारा भवितुमर्हति। एतत् द्वयमस्ति, कर्तृद्वारा भवितुमर्हति, अन्यथा कर्मद्वारा भवति क्रिया। तर्हि तत्र तद्वारा इत्युक्ते तद्वयमपि तत्र किं भवति? आधारः भवितुमर्हति। तदेव तत्र उक्तं, कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञं स्यात् इति तस्य विवरणमस्ति। तन्निष्ठक्रियायाः आधारः कर्ता अथवा कर्म, तेषु वर्तमान तन्निष्ठ, तत्र विद्यमान तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञकं स्यात् इति सूत्रार्थः। तत्र कर्तरि विद्यमानक्रियायाः, तत्र पुनः कर्मणि विद्यमानफलस्य वा इति उभयमपि अस्ति। पश्यतु कथं तस्य विवरणं पश्यतु। अत्र फुल् स्टॉप् अस्ति वस्तुतः, अत्र सूत्रार्थः इत्यत्र तद् वस्तुतः अत्र एतत् वाक्यम् अत्र पूर्णं भवति, तत् मुद्रणे तन्न आगतं कदाचित्।
पश्यामि अन्यथा कन्फ्यूषन् अत्र पुष्प भवति इदानीं तथा पठनीयमस्ति भवता पश्यतु अत्र एवं प्रयोगः किं कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकं कर्मसंज्ञं स्यात् इति तत्र सूत्रार्थः एवं कर्तरि विद्यमानक्रियायाः कर्मणि फलाश्रयः अस्ति खलु कर्मणि विद्यमानफलस्य वा आधारः कर्मणि कर्तरि इत्युक्ते कर्तरि विद्यमानक्रियायाः कर्मणः कर्मणि विद्यमानफलस्य वा आधारः अधिकरणसंज्ञकः भवति तत्र पश्यामः वयं एतस्य भिन्नभिन्न उदाहरणानि सन्ति किञ्चित् विस्तृतं विवरणम् अत्र आवश्यकं भवति तत्र पश्यतु बालः कटे उपविशति इति एकम् उदाहरणं बालः कटे उपविशति तत्र पश्यतु तत्र उपविशति इति अस्ति उपविशति इति उपसर्गपूर्वक विषधातोः अर्थः कः तत्र पश्यतु यत्किञ्चित् देशसंयोगरूपं फलं तदनुकूलक्रिया च कस्यापि धातोः तद्वयम् आतिथः स्मरामः व्यापारः इत्यर्थ व्यापारः फलम् इति अर्थद्वयं तत्र क्रियापदमस्ति उपविशति उपविशति इत्यस्य कथमस्ति उप इति उपसर्गः विशति इति क्रिया उपसर्गपूर्वक विशति तस्य किं भवति तस्य धातोः अर्थात् क्रियायाः अर्थः कः तत्र तिङः अर्थः कः अस्ति तत्र धातोः अर्थः कः यत्किञ्चित् देशसंयोगरूपं फलम् उपविशति इत्यत्र एकदेशेन सह तत्र संयोगः भवति तत् वयं जानीमः एकदेशसंयोगः भवति इति तत्र अस्ति तदनन्तरं पुनः अपरः विषयः कः अस्ति तदनुकूलव्यापारः अर्थात् एकदेशसंयोगरूप व्यापारः तदनुकूलक्रिया देशसंयोगरूप अनुकूलक्रिया देशसंयोगानुकूलक्रिया च इति क्रियाव्यापारः अनन्तरं देशसंयोगरूपं फलम् इति तत्र धातोः फलम् अनन्तरं व्यापारः च तत्र पश्यतु उपवेशनक्रिया अस्ति उपवेशनक्रियायाः आश्रयः कः अस्ति बालः अस्ति उपवेशनक्रियायाः आश्रयः बालः तस्मात् बालः अस्मिन् वाक्ये कर्ता बालः उपविशति बालः इति क्रियाश्रयः व्यापाराश्रयः इदानीं बाले विद्यमानायाः क्रियायाः कीदृशक्रिया अस्ति उपविशति इति क्रिया तस्य क्रियायाः आधारः किं भवति तस्याः क्रियायाः आधारः कटः कारण उपवेशनक्रिया कमपि आधारं विना न भवितुमर्हति उपवेशनाय कुत्रचित् देशसंयोगः अपेक्षितः एव देशसंयोगेन विना तत्र सा व्यापारः पूर्णतः न भवति तस्मात् तस्य अन्तर् संयोगाय देशसंयोगाय कश्चन आधारः आवश्यकः सः आधारः अत्र अस्ति कटः तस्मात् कटः इति अत्र वाक्ये कटः अधिकरणं भवति कारणं कटः उपवेशनक्रियायाः आधारः अस्ति कटः उपवेशनक्रियायाः आधारः अस्ति इति कृत्वा कटः किमस्ति कटः अत्र कटः आधारः भवति पश्यतु इति कर्तृनिष्ठक्रियायाः आधारः कर्तृनिष्ठक्रियायाः आधारः भवति तत्र बाले विद्यमानायाः क्रियायाः आधारः कटः तस्मात् कटः अत्र अधिकरणम् आधारो अधिकरणम् इति इदम् उदाहरणं कर्तृनिष्ठक्रियायाः उदाहरणम् अस्ति इदानीं कर्मनिष्ठ इति विषयः अस्ति तस्मिन् विषये वयं पश्यामः कर्मनिष्ठक्रियायाः उदाहरणं वयं पश्यामः तत्र एवमस्ति उदाहरणं पश्यतु सूदः ओदनं स्थाल्यां पचति सूदः ओदनं स्थाल्यां पचति पच धातोः अर्थः कः पिक्लित्तिरूपं फलं मृदुविषदत्वं यदा पचति इति वयं जानीमः पच धातोः अर्थः पिक्लित्तिरूपफलमस्ति तदनुकूलव्यापारः च पिक्लित्तिरूपफलं भवति
तदनुकूलक्रिया च इति तदनुकूलव्यापारः च किं पचति इत्यस्य अर्थः। तत्र पश्यतु, पाकक्रिया अस्ति, पाकव्यापारः अस्ति, विक्लित्तिरूप तत्र व्यापारः भवति। तत्र पाकक्रियायाः आश्रयः सूतः। सूतः अत्र कर्ता अस्ति। सूतः कर्ता अस्ति। सूतः पचति इत्युक्ते सः स्थालिकायाम् उपविश्य पाकं करोति इति तु नास्ति। अथवा सूतः तत्र केवलं कर्ता अस्ति। सूतः कर्ता अस्ति। विक्लित्तिरूपफलाश्रयः अस्ति अत्र किं कर्म ओदनः। विक्लित्तिरूपफलाश्रयः अस्ति ओदनः, तस्मात् तत् कर्मकारकम्। इदानीं पश्यतु, तत्र इदानीं कस्य आधारः अस्ति स्थालिका? कर्तुः आधारः वा कर्मणः आधारः वा? अत्र कर्तुः आधारः न भवति खलु, अत्र कर्मणः आधारः भवति। तत् पश्यतु, विक्लित्तिरूपफलाश्रयः ओदनः कर्म, कर्मभूते ओदने वर्तमानस्य विक्लित्तिरूपफलस्य आधारः किमस्ति? स्थाली। विक्लित्तिरूपफलस्य फलं नाम विक्लित्तिरूपं, तस्य फलस्य आधारः अस्ति स्थाली। कर्तृनिष्ठ क्रिया नास्ति अत्र, कर्तृनिष्ठविषयः नास्ति तस्य। कारणं कर्तुः आधारः नास्ति पाकक्रियायां स्थाली इति। पाकक्रियायां स्थाली कर्तुः आधारः न भवति, सः तु कर्मणः आधारः। कर्म नाम किमस्ति अत्र? ओदनमस्ति। ओदनस्य आधारः अथवा फलाश्रयस्य विक्लित्तिरूपफलस्य आधारः स्थाली। अतः स्थाली अत्र अधिकरणं भवति इति तस्य अर्थः। इदानीं पश्यतु, कर्मनिष्ठक्रियायाः कथम् उदाहरणं भवति, कर्तृनिष्ठक्रियायाः कथम् उदाहरणं भवति इति वयम् इदानीं दृष्टवन्तः। तत्र कर्तृनिष्ठक्रियायाः स्पष्टमस्ति, बालः कटे उपविशति। तत्र उपवेशनव्यापारस्य कर्ता बालः, तस्य विद्यमानायाः क्रियायाः आधारः अत्र किमस्ति? बाले विद्यमान उपवेशनक्रियायाः आधारः कटः। तस्मात् तत्र कर्तृनिष्ठक्रियायाः आधारः कारकम् अधिकरणम् इति अत्र कटे इति सप्तमी। अत्र तु कर्मनिष्ठाधारः सूतः ओदनं स्थाल्यां पचति। तर्हि कर्म अस्ति ओदनं, तस्य ओदनस्य अथवा विक्लित्तिरूपफलस्य आधारः स्थाली। अतः स्थाली अधिकरणं भवति। इदानीं तस्मिन् विषये किञ्चित् विवरणमस्ति, तदपि वयं पठामः। बालः कटे उपविशति इति उदाहरणे उपवेशनक्रिया बाले अस्ति, अतः साक्षात् क्रियायाः तत्र आधारः बालः एव। बालद्वारा क्रियायाः आधारः कटः। सूतः ओदनं स्थाल्यां पचति, स्थाल्यां पचति इत्यस्ति। स्थाल्यां पचति इति पठनीयमस्ति। स्थाल्यां पचति इत्यत्र स्थाल्यां पचति इत्यत्र पचति इति उदाहरणे विक्लित्तिरूपं फलम् ओदने अस्ति, अतः साक्षात् फलस्य आधारः ओदनमेव। ओदनद्वारा फलस्य आधारः स्थाली। अतः सर्वत्र परम्परया क्रियायाः फलस्य वा आधारः एव अधिकरणं भवति इति ज्ञेयम्। कर्तुः कर्मणः वा आधारः अधिकरणं भवति इति बालान् उद्दिश्य तत्र बोधनं भवति। तत्र बालान् उद्दिश्य बोधनं भवति इति तस्य अर्थः। कर्तुः कर्मणः वा आधारः इति, परन्तु तथा एवं नास्ति। तत्र तस्य आशयः एवमस्ति, पूर्णविवरणम् एवमस्ति। कर्तुः कर्मणः वा आधारः इत्युक्ते एवं कर्तुः आधारः कर्मणः आधारः इति कथं तत्र आधारत्वं प्राप्नोति इति विषये अत्र विवरणं कृतमस्ति। कारणं सर्वत्र परम्परया क्रियायाः फलस्य वा आधारः एव अधिकरणं भवति, अन्यथा तु न भवति। कारणं तत्र अन्यथा तस्य क्रिया इति साक्षात् कर्तुः कर्मणः वा आधारः अधिकरणं भवति इति अपि वदन्ति, पाठयन्ति च, परन्तु तत्तु केवलं यदा अत्रापि किञ्चित् मुद्रणदोषः अस्ति।
तत्र बालान् उद्दिश्य इति पठनीयमस्ति। यत्र अत्र बालान् उद्दिश्य कर्तुः कर्मणः वा आधारः इति बालान् उद्दिश्य इति भवति। अत्रापि एकलघुमुद्रणं दोषः इदानीमेव कृत्वा एतदर्थं स्थापयामि, अन्यथा एतत् सर्वदा भवति। एकक्षणम्। आम् एकक्षणम्। तर्हि एवं तस्य विवरणमस्ति। इदानीम् एतद् अधिकरणम् इति विषये यदा पर्याप्तमात्रं विवरणम् अभवत् इति अहं पश्यामि। पुनरेकवारं तत्र कथनस्य आशयः ज्ञातः। साक्षात् फलस्य आधारः ओदनमेव, तस्मात् ओदनद्वारा फलस्य आधारः स्थाली इति उक्तम्। अतः सर्वत्र परम्परया क्रियायाः फलस्य वा आधारः एव अधिकरणं भवति इति ज्ञेयं। कर्तुः कर्मणः वा आधारः अधिकरणं भवति इति बालान् उद्दिश्य बोधनं वरम् इति। तत्र भवन्तः न, एतत् केवलं सामान्यबालकानाम् उद्दिश्य एवं करणीयम् इत्यर्थः। भवन्तः सर्वे प्रौढाः, भाषाविषये बालाः एव, तद्भिन्नः विषयः। अस्तु नाम, तर्हि वयम् एतावत्पर्यन्तम् एतस्य विवरणं कृत्वा वयम् अग्रे गच्छामः। तत्र एवमस्ति, आधारो अधिकरणम्। इदानीम् एतस्य सूत्रस्य विषये पर्याप्तमात्रं विवरणं जातम् इति अहं पश्यामि। तर्हि अत्र एतस्य उदाहरणं तु अग्रिमसूत्रेण सह वयं पश्यामः। तत्र किमस्ति, सप्तम्यधिकरणे च इति अग्रिमं सूत्रं। तेन सूत्रेण सह वयम् एतस्य उदाहरणानि तत्र पश्यामः। तत्र पश्यतु, सप्तम्यधिकरणे च इति तत्र सूत्रं। तत्र कानिचन वार्तिकानि अपि सन्ति, एतेन सह पठनीयानि सन्ति अस्माभिः। सप्तमी अधिकरणे च इति त्रिपदं सूत्रं। सप्तमी अधिकरणे च इति अस्ति। तत्र त्रिपदं सूत्रमस्ति। सप्तमी इति प्रथमा एकवचनम्, अधिकरणे इति सप्तमी एकवचनं, च इति अव्ययम् इति तत्र सप्तमी अधिकरणे च इति त्रिपदं तत्र सूत्रं। तत्र पश्यामः चेत् तत्र किमस्ति, अधिकरणे सप्तमी स्यात्। सूत्रार्थः, तत्र एका अनुवृत्तिः अस्ति। तत्र का अनुवृत्तिः अस्ति, च इति चकारग्रहणं कृतमस्ति सूत्रे। चकारग्रहणेन तत्र चकारग्रहणं दत्तमस्ति इति कृत्वा चकारग्रहणेन किं स्वीकर्तव्यं, दूरान्तिकार्थेभ्यः इति तत्र सूत्रमस्ति। इदं सूत्रं दूरान्तिकार्थेभ्यः द्वितीया च इति सूत्रं। दूरान्तिकार्थेभ्यः द्वितीया च इति सूत्रात् दूरान्तिकार्थेभ्यः इति अनुवर्तते, तस्य अनुवृत्तिः भवति अत्र। तदेव चकारग्रहणेन सप्तम्यधिकरणे च इति सूत्रे चकारग्रहणेन दूरान्तिकार्थेभ्यः इति अस्माभिः अत्र अनुवर्तनीयमस्ति इति एकः विषयः। तदा पश्यामः, सप्तमी भवति, सप्तमी विभक्तिः भवति अधिकरणे कारके चकारात् दूरान्तिकार्थेभ्यश्च इति अस्ति। सप्तमी विभक्तिः भवति अधिकरणे कारके चकारात् दूरान्तिकार्थेभ्यश्च इति तत्र सूत्रार्थः, सामान्यसूत्रार्थः। अर्थात् अधिकरणे कारके सप्तमी विभक्ति भवति, दूरान्तिकार्थेभ्यः, दूरान्तिकार्थेभ्यः अधिकरणार्थे सप्तमी भवति, दूरान्तिकार्थेभ्यः शब्देभ्यः इति तत्र सप्तमी विभक्ति भवति इत्यर्थः। दूरवाचकशब्दः, अन्तिकवाचकशब्दः, तत्र द्वितीया अपि भवति, तत् वयं पूर्वं दृष्टवन्तः। तत्र एतदपि भवति, अर्थात् तत्र सप्तमी विभक्तिरपि भवति। तस्य उदाहरणं वयं पश्यामः।
तदनन्तरं पश्यामः यदा यदा वनस्य दूरे अन्तिके वा इत्यादि उदाहरणानि सन्ति तत्र तद् वयम् अग्रे पश्यामः। दूरान्तिकार्थेभ्यः इति भागं वयं किञ्चित् पार्श्वे स्थापयामः। प्रथमं तु वयम् इदं पश्यामः। अधिकरणे कारके सप्तमी विभक्ति भवति इति विषयम् अधिकृत्य वयम् अग्रे चर्चां कुर्मः। तत्र पश्यतु, अधिकरणे सप्तमी स्यात् इति अस्ति। अधिकरणे सप्तमी स्यात् इति अस्ति। चकारात् दूरान्तिकार्थेभ्यः इति सिद्धान्तकौमुद्याम्। अत्र एकः महत्त्वपूर्णः विषयः अस्ति। तत्र अत्र पश्यामः। इदानीं किञ्चित् अहम् एतत् स्लैड् द्वारा भवतां पुरतः उपस्थापयामि। पश्यतु, अत्र सप्तमी विभक्ति। तत्र एवमपि यत्रापि अस्ति कारकसप्तमी इति भवति। अनन्तरं पुनः किं किं भवति, तत्र कारकसप्तमी अस्ति, अनन्तरम् उपपदसप्तमी अस्ति, अनन्तरं कर्मप्रवचनीयसप्तमी अस्ति। इति सप्तमी अपि त्रिधा भवति। किं किं भवति, कारकसप्तमी अपि भवति, उपपदसप्तमी विभक्तिरपि भवति, कर्मप्रवचनीयसप्तमी अपि भवति, तथा सप्तमी त्रिधा इति अस्ति। तत्र तत्र कथमस्ति इति विवरणं तत्र पश्यतु भवन्तः। अधिकरणसंज्ञां पुरस्कृत्य प्रवृत्तमानां सप्तमी कारकसप्तमी वयं जानीमः, कारणं वयम् इतः पूर्वम् एतत् सर्वं पठितवन्तः। तत्र कारकसप्तमी इत्युक्ते अधिकरणसंज्ञा अस्ति। तत्संज्ञा यत्र अधिकरणसंज्ञा भवति तस्मिन् अधिकरणकारके तत्र या संज्ञा भवति सा संज्ञा तत्र किं भवति, पुरस्कृत्य प्रवर्तमाना सप्तमी कारकसप्तमी इति भवति। अधिकरणसंज्ञा च एकेनैव सूत्रेण विहिता। तत्र अधिकरणसंज्ञाविधायकसूत्रम् एकमेव अस्ति। तत्र आधारो अधिकरणम् इति। यदा अधिकरणसंज्ञा प्रवृत्ता भवति तदा सप्तम्यधिकरणे च इति सूत्रेण अधिकरणे सप्तमी स्यात् चकारात् दूरगति इति सूत्रेण सप्तमी प्रवर्तते। तत्र बहुभिः सूत्रैः वार्तिकैः च उपपदसप्तमी विहिता अस्ति। तत्र उपपदसप्तमी अपि अस्ति, परन्तु तस्य कृते अनेकानि सूत्राणि सन्ति। परन्तु आधार अर्थे अधिकरणसंज्ञाविधायकं सूत्रं तु तत्र एकमेव अस्ति। तत्र पश्यतु, उपपदविभक्तिविषयाः बहु सन्ति इति उक्तं। तत्र कर्मप्रवचनीयसंज्ञां पुरस्कृत्य सप्तमी तु एकेनैव सूत्रेण तत्र विहिता भवति इति अस्ति। तत्र इदं तत्र एतावत् तत्र कर्मप्रवचनीयम् एकमस्ति। बालः कटे उपविशति, पाचकस्थाल्याम् ओदनं पचति, तस्य पठने तत्र पश्यतु, अत्र किञ्चित् विवरणम् अस्ति। इदानीं वयं किञ्चित् अत्र पश्यामः। तस्य पठने इच्छा अस्ति, तिलेषु तैलम् अस्ति इति कानिचन उदाहरणानि तत्र सन्ति सप्तमी विषयकाः। के कानि वाक्यानि? बालः कटे उपविशति, पाचकः स्थाल्याम् ओदनं पचति, तस्य पठने इच्छा अस्ति, तिलेषु तैलम् अस्ति इति चत्वारि वाक्यानि अत्र दत्तानि सन्ति। तत्र पश्यतु, वयं जानीमः आधारो अधिकरणम् इति विषयं तु जानीमः। वयं तस्मिन् विषये इदानीं चर्चामपि कृतवन्तः। कर्तृद्वारा तन्निष्ठाक्रियायाः आधारः कारकम् अधिकरणसंज्ञः स्यात् इति वयं पठितवन्तः। आधारः त्रिधा इति तदेकः महत्त्वपूर्णविषयः अत्र अस्ति। तत्र आधारस्य त्रैविध्यमस्ति। आधारः एकः प्रकारः न भवति, त्रिधा भवति आधारः। आधारत्रैविध्यम् इति तत्र विषयः। तत्र एकः आधारः अस्ति औपश्लेषिकः आधारः। द्वितीयः आधारः भवति वैषयिकः आधारः। तृतीयः आधारः भवति अभिव्यापकः आधारः इति आधारः त्रिधा भवति। तद् आधारत्रैविध्यम् अत्र उच्यते। आधारस्य त्रैविध्यमस्ति। औपश्लेषिकः आधारः, वैषयिकः आधारः,
अभिव्यापकश्च आधारः इति तत्र त्रिधा तत्र आधारः भवति इत्यर्थः। यदा तत्र औपश्लेषिक इदानीम् अग्रे गच्छामः। तत्र किं किम् अस्ति? औपश्लेषिकं नाम किमस्ति? उपश्लेषः। उपश्लेषः नाम संयोगः। उपश्लेषः नाम संयोगः। संयोगेन यद्भवति उपश्लेषः संयोगः। उपश्लेषेण यः उपश्लेषस्य तत्र कश्चन एवं भवति, आधारः भवति, आधेयः भवति। आधारः आधेयः एतयोः द्वयोः मध्ये संयोगसम्बन्धः भवति। आधार आधेययोः मध्ये संयोगसम्बन्धः भवति। तत्र औपश्लेषिकः आधारः इति उच्यते। कीदृशः सम्बन्धः? संयोगसम्बन्धः भवति इति तत्र औपश्लेषिकः आधारः इति भवति। तत्र पश्यतु, एकदेशव्याप्तिरूपः आधारः औपश्लेषिकः इत्युच्यते। कथं भवति? एकदेशव्याप्तिरूपः एकदेशव्याप्तिरूपः आधारः औपश्लेषिकः इति अस्ति। सः च संयोगमूलकः समवायमूलको वा भवति इति द्विधा भवति। संयोगः तत्र एकदेशव्याप्ति। एकदेशव्याप्ति तत्र कथं भवितुमर्हति? कीदृशः अर्थाधारः? संयोगमूलकः अपि भवति, समवायमूलकः अपि भवति। अयम् आधारः स्वस्य एकदेशव्याप्तिरूपः भवति, न तु सकलावयवव्याप्तिरूपः। एकः गत्वा उपविशति इति कृत्वा तस्य पूर्णरूपेण तत्र सकलावयवव्याप्तिः न भवति। तत्र यः यत्र उपविशति तस्य भागस्य संयोगः भवति। अन्यथा यदा शयनं करोति, कटे श्वेते इति तस्य भागस्य भवति, तत्र सर्वत्र व्याप्तिः इति न भवति। तदेव एकदेशव्याप्तिरूपः इति उच्यते, न तु सकलावयवव्याप्तिरूपः इति अस्ति। तदेव अयम् आधारः स्वस्य एकदेशव्याप्तिरूपः भवति, न तु सकलावयवव्याप्तिरूपः भवति। यथा कटे उपविशति इति उदाहरणं। कटे उपविशति इत्यत्र अत्र कटः उपवेशनक्रियायाः आधारः, किन्तु उपवेशनक्रिया कटस्य एकदेशे भवति, न तु कृष्णे कटे। कट इति कटस्य परिमाणं भवन्तः एवं मां न पृच्छन्तु। कटं लघु अस्ति, उपविशति स्थूलः चेत् तर्हि कटं व्याप्य भवति खलु इति प्रश्नः न पृष्टव्यः। अहं सामान्यव्यवहारं वदामि। अहं तु अपवादात्मकविषयं न वदामि। किञ्चित् लघुकटः अस्ति, तत्र किञ्चित् 150 किलो परिमितमनुष्यः उपविशति, तर्हि कटं लघु भवति, तत्र तु व्याप्तिः भवत्येव। मम तादृश अपवादात्मकविषयः अत्र चर्चायाः नास्ति। सामान्य बृहदाकारस्य कटं सामान्यकायः एकः उपविशति चेत् कटस्य एकस्मिन् भागे तद्भवति। पूर्णकटं व्याप्य तु न तु कृष्णे कटे इति अस्ति। तत्र पश्यतु, अत्र सम्बन्धः संयोगः। अत्रत्य संयोगः किं भवति? तत्र संयोगसम्बन्धः। अतः अयम् औपश्लेषिकः आधारः इति भवति। तत्र कर्तृनिष्ठक्रियायाः औपश्लेषिकस्य आधारस्य उदाहरणम् इदम्। इदानीं ज्ञातं स्यात्, कर्तृनिष्ठक्रिया अस्ति उपवेशनक्रिया, तस्याः क्रियायाः आधारः अत्र कटः। तस्मात् आधारो अधिकरणसूत्रेण अधिकरणसंज्ञा, सप्तम्यधिकरणे च इति सूत्रेण अत्र सप्तमी विभक्ति। अयं कीदृशः आधारः? औपश्लेषिकः आधारः। तत्रापि पुनः विशेषः अस्ति। तत्र पुनः अपि अस्ति, तत्र संयोगरूपात्मकः औपश्लेषिकः आधारः एषः। संयोगरूपात्मकः भवति औपश्लेषिकः आधारः। अत्र सम्बन्धः संयोगः। तस्मात् तत्र कर्तृनिष्ठक्रियायाः औपश्लेषिकः आधारः अत्र कटः इति तस्य अर्थः। द्वितीयम् उदाहरणं वयं पठितवन्तः। पाचकः स्थाल्याम् ओदनं पचति इति अस्ति। तत्रापि एषः अपि औपश्लेषिकः अस्ति। उपश्लेषः भवति।
स्थाल्याः तत्रापि विषयं स्थाल्याः पूर्णं यथा कुक्कर् मध्ये भवन्तः ओदनं कुर्वन्ति तर्हि तस्य एकदेशव्याप्तिरेव भवति खलु तत्र तत्र पूर्णं तत्र किं न भवति सकलावयवव्याप्तिः न भवति एकदेशव्याप्तिः भवति तर्हि अत्र कर्मनिष्ठक्रिया कर्मनिष्ठक्रियायाः औपश्लेषिकः आधारः स्थाली एषोऽपि औपश्लेषिकः एव अत्र कर्मनिष्ठक्रियायाः तत्र किं भवति स्थाली आधारः ओदनस्य आधारः कर्म ओदनमस्ति तस्य ओदनस्य आधारः ओदनं पचति आश्रयः ओदनं तस्य आश्रयः तस्य आधारः स्थाली औपश्लेषिकः आधारः एवं तत्र कर्मनिष्ठक्रियायाः आधारः स्थाली कर्मनिष्ठक्रियायाः आधारः स्थाली एषोऽपि औपश्लेषिकः एव औपश्लेषिकः विषयः अस्ति तदेव तत्र औपश्लेषिकः इत्यस्य कर्तृनिष्ठ कर्मनिष्ठ एतद् उदाहरणद्वयं तत्र अस्माभिः दृष्टम् इदानीं वयं किञ्चित् अग्रे गच्छामः औपश्लेषिकः आधारः तदनन्तरं यदा तत्र वस्तु कटे उपविशति इति अस्माकं पुस्तकेपि अस्ति स्थाल्याम् ओदनं पचति इति तत्र पुनः अग्रे पश्यामः विषयतादिसम्बन्धमूलकः आधारः वैषयिकः तत्र कश्चन विषयः भवति अत्रापि संयोगः समवायो वा अत्र किं भवति अत्र संयोगो वा समवायो वा न भवति अतः औपश्लेषिक अभिव्यापकता अतिरिक्तः सर्वः अपि आधारः वैषयिकः एव तत्र औपश्लेषिक अभिव्यापक अतिरिक्तः सर्वः वैषयिकः आधारः अत्र किं नास्ति संयोगः नास्ति समवायोऽपि नास्ति यदा उदाहरणं पश्यतु पठने इच्छा अस्ति आधारे भेदः अस्ति अत्र कटे उपविशति इत्यत्र आधारः अनन्तरं पठने इच्छा अस्ति इत्यत्र पठनम् आधारः तत्र पश्यतु पठनविषयिणी इच्छा इत्यर्थः पठने इच्छा अस्ति इत्युक्ते कः अर्थः पठनविषयिणी इच्छा अस्ति इत्यर्थः तत्र पठनम् आधारः अत्र औपश्लेषिकविषयः नास्ति अत्र सम्बन्धः वा भवतु समवायः वा भवतु नास्ति कारण सम्बन्धार्थं द्रव्यं द्वयम् आवश्यकं तत्रैव सम्बन्धः भवति अत्र तु द्रव्यविषयः एव नास्ति अत्र तु द्रव्यं नास्ति अत्र विषयः अस्ति तस्मात् पश्यतु सम्बन्धश्च विषयता न संयोगः न समवायः सम्बन्धः कथमस्ति सम्बन्धश्च विषयता सम्बन्धः अत्र विषयता अस्ति तत्र संयोगसम्बन्धः वा समवायसम्बन्धः वा नास्ति इदं ज्ञेयं तत्र एकं वाक्यम् अग्रे वदति तत्र पक्षिणः आकाशे डयन्ते शिष्यः गुरौ वसति अत्र किं किमस्ति शिष्यः गुरौ वसति इत्यादीनि वैषयिकस्यैव उदाहरणानि न हि किं भवति तत्र न हि अत्र इति पठनीयमस्ति अत्र संयोगः अत्र किञ्चित् मुद्रणदोषः जातः पश्यतु एकवारम् अत्र यथा पठने इच्छा अस्ति पठनविषयिणी इच्छा इत्यर्थः यदा सम्बन्धश्च विषयता पक्षिणः आकाशे डयन्ते शिष्यः गुरौ वसति इत्यादीनि वैषयिकस्यैव उदाहरणानि न हि अत्र संयोगः अथवा अत्र न हि समवायः इति सम्बन्धः वा अतो यत्र संयोग-समवाय-सम्बन्धौ न भवतः तत्र सर्वत्रापि वैषयिकः आधारः इति निश्चेतव्यम् एषः प्रश्नः भवति आकाशे डयन्ते इति अस्ति आकाशे डयन्ते इत्यत्र औपश्लेषिक आधारः नास्ति कारणम् आकाशः इति औपश्लेषणं कुत्र भवति तत्र तु संयोगसम्बन्धः न भवितुमर्हति तत्र समवायसम्बन्धः अपि न भवितुमर्हति तत्र वैषयिक आधारः इति तत्र तद् शिष्यः गुरौ वसति गुरौ समीपे गुरुसमीपे वसति इत्यर्थः तत्रापि एवमेव अस्ति शिष्यः गुरौ वसति इत्यत्रापि एवमेव भवति किमर्थं गुरौ वसति इत्यत्र औपश्लेषिकः आधारः नास्ति
सम्बन्धः भवति तत्र एवम् अतः यत्र संयोगसमवायसम्बन्धौ न भवतः तत्र सर्वत्रापि वैषयिकः आधारः भवति इति औपश्लेषिकः आधारः एवं भवति अनन्तरं तत्र वैषयिकः आधारः इति द्वितीयः तृतीयः आधारः भवति अभिव्यापकः आधारः अभिव्यापक आधारेण सह वयं श्वः अस्माकं वर्गस्य आरम्भं कुर्मः अद्य वयम् अत्र तिष्ठामः शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।